सहस्रदलपद्मस्थ कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतावाससा ईषद्दास्यां प्रसन्नास्यां शश्वत्सु स्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां ध्यानेनानेन तां ध्यात्या नानागुणसमन्विताम्। अस्य श्री सौभाग्यलक्ष्मीकवच महामन्त्रस्य ब्रह्म ऋषिः गायत्री छन्दः। श्री सौभाग्यलक्ष्मी देवता श्री सौभाग्यलक्ष्मी प्रीत्यर्थे श्री सौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहरिजपता मखिलेप्सितदायकम्। सावधानमना भूत्वा शृणुत्वं सुखसत्तमा अनेकजन्मसंसिद्धिं लभ्यं मुक्तिफलं प्रदम्। धनधान्यमहाराज्या सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्टपे तन्मध्ये सुस्थितां देवीं मनीषी जनसेविताम्। सुस्नातां पुष्पसुरभि क्लुटिलालकबन्धनां पूर्णेन्दुबिम्बवदना मर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां कामकोदण्डभुवनेश्वरीं तिलप्रसवसंस्पर्धी नासिकालाङ्कृतां श्रियं कुन्दकुट्मलदन्तां तां हन्दूकाधरपल्लवां दर्पणाकारविमला कपोलद्वितयोज्ज्वलां रत्नताटङ्कविलसत् कर्ण्वद्वितीयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रसूं तारहारी मणिहारी कुचकुम्भविभूषितां रत्नाङ्गदादिविलसत् करपद्मचतुष्टयां कमले च सुप्रत्यध्यामृभयं ददतीं परं रोमराजिकलाचारु भुग्ननाभितलोदरी पट्टुवस्त्रसमुद्भासी सुनीताम्बादिलक्षणां काञ्चनस्तम्भविभ्राज द्वारसूरुसुशोभिताम्। स्मरकाहालिकागर्व हरिजङ्घां हरिप्रियां कमरीवृष्टसदृशा पादाभ्यां चन्द्रसन्निभाम्। पङ्कजोदरलावण्या सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षिताम्। पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां। सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीम्। एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्। एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्। सहस्रदलपद्मस्थ कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं। रत्नभूषणभूषाढ्यां शोभितां पीतावाससा ईषद्दास्यां प्रसन्नास्यां शश्वत्सुस्थिरयौवनां। सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। ध्यानेनानेन तां ध्यात्या नानागुणसमन्विताम्। अस्य श्री सौभाग्यलक्ष्मीकवचमहामन्त्रस्य ब्रह्म ऋषिः गायत्री छन्दः। श्री सौभाग्यलक्ष्मी देवता श्री सौभाग्यलक्ष्मी प्रीत्यर्थे श्री सौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदम् सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहरिजपता मखिलेप्सितदायकम्। सावधानमना भूत्वा शृणुत्वं सुखसत्तमा अनेकजन्मसंसिद्धिं लभ्यं मुक्तिफलं प्रदम्। धनधान्यमहाराज्या सर्वसौभाग्यकल्पकम् सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्टपे तन्मध्ये सुस्थितां देवीं मनीषी जनसेविताम्। सुस्नातां पुष्पसुरभि क्लुटिलालकबन्धनां पूर्णेन्दुबिम्बवदना मर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां कामकोदण्डभुवनेश्वरीं तिलप्रसवसंस्पर्धी नासिकालाङ्कृतां श्रियम् कुन्दकुट्मलदन्तां तां हन्दूकाधरपल्लवां दर्पणाकारविमला कपोलद्वितयोज्ज्वलां रत्नताटङ्कविलसत् कर्ण्वद्वितीयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रसूं तारहारी मणिहारी कुचकुम्भविभूषितां रत्नाङ्गदादिविलसत् करपद्मचतुष्टयां कमले च सुप्रत्यध्यामृभयं ददतीं परं रोमराजिकलाचारु भुग्ननाभितलोदरीं पट्टुवस्त्रसमुद्भासी सुनीताम्बादिलक्षणां काञ्चनस्तम्भविभ्राज द्वारसूरुसुशोभिताम् स्मरकाहालिकागर्व हरिजङ्घां हरिप्रियां कमरीवृष्टसदृशा पादाभ्यां चन्द्रसन्निभां पङ्कजोदरलावण्या सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरीलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीं एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम् एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्। सहस्रदलपद्मस्थ कर्णिकावासिनीं परां शरत्पार्वणकोटीन्दु प्रभामुष्टिकरां परां स्वतेजसा प्रज्वलन्तीं सुखदृश्यां मनोहरां प्रतप्तकाञ्चननिभशोभां मूर्तिमतीं सतीं रत्नभूषणभूषाढ्यां शोभितां पीतावाससा ईषद्दास्यां प्रसन्नास्यां शश्वत्सु स्थिरयौवनां सर्वसम्पत्प्रदात्रीं च महालक्ष्मीं भजे शुभां। ध्यानेनानेन तां ध्यात्या नानागुणसमन्विताम्। अस्य श्री सौभाग्यलक्ष्मीकवच महामन्त्रस्य ब्रह्म ऋषिः गायत्री छन्दः। श्री सौभाग्यलक्ष्मी देवता। श्री सौभाग्यलक्ष्मी प्रीत्यर्थे श्री सौभाग्यलक्ष्मी कवचस्तोत्रजपे विनियोगः। महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं दुष्टव्याधिविनाशनं ग्रहपीडाप्रशमनं ग्रहारिष्टप्रभञ्जनं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं पुत्रपौत्रप्रजननं विवाहप्रदमिष्टदं चोरारिहरिजपता मखिलेप्सितदायकम्। सावधानमना भूत्वा शृणुत्वं सुखसत्तमा अनेकजन्मसंसिद्धिं लभ्यं मुक्तिफलं प्रदम्। धनधान्यमहाराज्या सर्वसौभाग्यकल्पकं सकृत्स्मरणमात्रेण महालक्ष्मी प्रसीदति। क्षीराब्धिमध्ये पद्मानां कानने मणिमण्टपे तन्मध्ये सुस्थितां देवीं मनीषी जनसेविताम्। सुस्नातां पुष्पसुरभि क्लुटिलालकबन्धनां पूर्णेन्दुबिम्बवदना मर्धचन्द्रललाटिकाम् इन्दीवरेक्षणां कामकोदण्डभुवनेश्वरीं तिलप्रसवसंस्पर्धी नासिकालाङ्कृतां श्रियम्। कुन्दकुट्मलदन्तां तां हन्दूकाधरपल्लवां दर्पणाकारविमला कपोलद्वितयोज्ज्वलां रत्नताटङ्कविलसत् कर्ण्वद्वितीयसुन्दरां माङ्गल्याभरणोपेतां कम्बुकण्ठीं जगत्प्रसूं तारहारी मणिहारी कुचकुम्भविभूषितां रत्नाङ्गदादिविलसत् करपद्मचतुष्टयां कमले च सुप्रत्यध्यामृभयं ददतीं परं रोमराजिकलाचारु भुग्ननाभितलोदरीं पट्टुवस्त्रसमुद्भासी सुनीताम्बादिलक्षणां काञ्चनस्तम्भविभ्राज द्वारसूरुसुशोभिताम्। स्मरकाहालिकागर्व हरिजङ्घां हरिप्रियां कमरीवृष्टसदृशा पादाभ्यां चन्द्रसन्निभाम्। पङ्कजोदरलावण्या सुन्दराङ्घ्रितलां श्रियं सर्वाभरणसंयुक्तां सर्वलक्षणलक्षिताम्। पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यं कारुण्यललितां कस्तूरिलेपिताङ्गिकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीम्। एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्। एवं ध्यात्या महालक्ष्मीं पटे तत्कवचं वरम्।